ओम श्री विष्णु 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 श्री श्री समस्त जगत उत्पत्ति स्थिति लय कारणस्य रक्षा शिक्षा विचरणस्य प्रणतपारिजातस्य अशेष पराक्रमस्य श्रीमदनंत वीर्यस्य आदिनारायणस्य अचिन्त्यापरिमी सत्याभ्रियमाणां महाजलोपमध्ये परिभ्रमतामनेककोटि ब्रह्माण्डानाम् एकतमे अव्यक्त अहंकार पृथिव्यतेजो वायव्याकाशाध्यावरणऋते अस्मिन् महद्ब्रह्माण्डखण्डे आधारशक्ति श्रीमदादिवाराहदष्टाङ्ग विराजिते कूर्मानन्तवासुकी तक्षक कुलिककरकोटक पद्म महापद्म शङ्खाध्यश्च महानावेव्रियमाणे रावत पुण्डरीक वामनकुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाश्च दिग्गजोपरिप्रतिष्ठानाम् अतल वितल सुतल तलातल महातल पाताल लोकानां परिभागे भूर्भुवः स्वः पुण्यकन्यास भूतभुर्लोक भुवर्लोक स्वर्लोक महर्लोक जनोलोक तपोलोक सप्तलोकाख्य सप्तलोकानामधो भागे चक्रवाल शैल महाबल वलय नाग मध्यवर्तिनो महाकाल महाफलराज देशस्य सहस्रफणामणिमण्डलमण्डिते दिग्दन्ती तुण्डादण्डोदण्डिते अमरावती अशोकवती भोगवती सिद्धवती गान्धर्ववती काञ्ची अवन्तिका अलकावती यशोवती पुण्यपुरी प्रतिष्ठिते लोकालोकाचलविल जिते लवणेक्षु सुरसुरा सर्पीदधि क्षीरोदकाण्ड प्रवृते भूर्भुवः स्वः जम्बोप्लक्षिपुष्पं च साकसाल्मलिपुष्कराख्य सप्तद्वीपयुते इंद्र कांस्य ताम्र गभस्ति नाग सौम्य गंधर्व चारण भारतेति नवखण्डमण्डिते स्वर्णगिरिकर्णिकोपेत महासुरोर्भारङ्कार 50 कोटि योजन विस्तीर्णे भूमण्डले अयोध्या मधुरामाया काशी काञ्ची अवन्तिका द्वारावती मोक्षदायि सप्तपुरी प्रतिष्ठिते सुमेरु निषद त्रिकूट रजतकूट यामकूट चित्रकूट हिमविन्ध्याचलानां महापर्वत प्रतिष्ठिते हरिवर्ष किंपुरुष भारतवर्षे दक्षिणे 9 सहस्रयोजन विस्तीर्णे मलयाचल सहाचल विन्ध्याचलानां उत्तरे स्वर्णपृष्ठ चन्द्रपृष्ठ चान्द्र सूत्र अवन्तकरमणक महारमणक पाञ्चजन्य सिंहल लङ्केश नवखण्डमण्डिते गंगा भागीरथी गोदावरी क्षिप्ताय महासरस्वती नर्मदा ताप्ती चंद्रभागा कावेरी पयोष्वी कृष्णा वीण्या भीमवती तुंगभद्रा ताम्रपर्णी विशालाक्षी भूर्भुवः स्वः चर्मण्वती वेत्रवती कौशिकी गण्डकी विश्वामित्री सरयूगतयो या ब्रह्मानन्दा महित्यनेक पुण्यानदी विराजिते दण्डकविद्धचम्पकबदरीक महिलाङ्गो भिक्षुक नैवेशिकदलीक देवदारवाक्य धारणयुते अनन्त श्रीभूषितैः ज्योतिषपीठाधीश्वरैः श्रीमत्शङ्कराचार्यैः ब्रह्मानन्द सरस्वती महाभागैः सम्पादित महायज्ञपावितायां भूमौ सकलदेवानां निवासभूमौ वेदभूमौ देवभूमौ सकल जगतस्तृष्टो पराध्वजीवनो द्वितीयपरार्धे 51तमे वर्षे प्रथममासे प्रथमपक्षे प्रथमदिवसे अनास्तृतीये यामे तृतीये मुहूर्ते रथान्तरादि द्वात्रिंशत्कल्पानां मध्ये अष्टमे श्री श्वेतवाराहकल्पे स्वायंभुवादिमन्वन्तराणां मध्ये सप्तमे वैवस्वन्तर मन्वन्तरे कृत त्रेता द्वापर कलिसंज्ञकानां चतुर्णां युगानां मध्ये वर्तमाने 28तमे कलियुगे कलिप्रथम पादे भारतवर्षे भरतखण्डे जम्बूद्वीपे अरयावर्तान्तर्गत ब्रह्मवर्तैर्देशे पुण्य विष्णुप्रयागक्षेत्रे त्रिवेणी सङ्गमक्षेत्रे गङ्गायाः पश्चिमतटे यमुनायाः उत्तरतटे कालिन्द्याः दिग्भागे बजः क्षेत्रान्तर्गते शिखरवीर आवास प्राङ्गणे प्रमादी नामाहुते षष्ठी। संवत्सराणां मध्ये अस्मिन् वर्षे प्रवादीनामधे संवत्सरे श्री सूर्ये दक्षिणायने हेमन्त ऋतौ महामांगल्य प्रथमासप्तमे मासे कार्तिक मासे शुभे शुक्लपक्षे शुभपुण्यतिथौ षष्ठम्यां नाम्नि महापुण्यफलमतिथौ गुरुवारवासरान्वितायाम् एवं ग्रहगुणगणविशेषणविशिष्टायाम् गोत्रः कश्यप गोत्रोत्पन्नस्य यजमाना अतुल कुमार शर्मणः सपत्नीकः सहितेन कश्यप गोत्रोत्पन्नस्य बोलिए प्रतिनिधि भूतोहम। अपना नाम गोत्र ले लीजिएगा। नामोहम गोत्रोत्पन्नोहम यजमानस्य स्थाने श्रुति स्मृति पुराणोक्त फलदात्यर्थं दैहिक दैविक भौतिक प्रयत्नार्थं सकलारिष्ट समपूर्वक आयु आरोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थं सिद्धिद्वारा अप्राप्तलक्ष्म्याः प्राप्त्यर्थं प्राप्तलक्ष्म्याः चिरकाल संरक्षणार्थं विशेषतः श्री महाकाली महालक्ष्मी महासरस्वती चरण कृपा प्राप्त्यर्थं श्री महाकाली महालक्ष्मी महासरस्वती देवता प्रसन्नार्थं श्री नवदुर्गा अनुग्रहतो कृतस्य सतचंडी यागाख्ये कर्मणि पूर्व संकल्पित कामना परिपूर्णार्थं पूर्व आवाहित स्थापित देवी देवानां यथोपचारैः पूजन पूर्वकं वर्णित ब्राह्मण पूजनं तथा च यथा विघ्नाः ब्राह्मण द्वारा चंडी पाठाख्यम् अहं करिष्ये। ओम।